पश्चादुत पूर्णा पुरस्तादुन्मध्यतः पौर्णमासी जिगाय तस्यां देवीः संवसन्तो महित्वा नाकस्य पृष्ठे समिषामदेमा स्वाहा इदं पौर्णमास्यै इदं न मम स्वाहा अंटूंदक वेसेटప్పుడు వేదునే स्वाहा అన్నకు ఓం వృషభం వాజినం వయం పౌర్ణమాసం यजामहे सनो ददात्वक्षिताम्रैमनु पदस्वतीं स्वाहा इदं पौर्णमास्यै इदं न मम ॐ प्रजापतेन त्वदेतान्यन्यो विश्वा जातानि प्रजापते नत्वदेतान्यन्यो विश्वारूपाणि परिभूज्य जाना यत्कामास्ते जुहुमस्तन्नो अस्तु वयं स्याम पतयोरयीणाम् इदं प्रजापतये इदं न मम ॐ पौर्णमासी प्रथमाय ज्यासी दह्नां रात्रीणामति सर्वरेषु ये त्वां यज्ञेर्यज्ञये अर्घयन्त्यमीते नाके सुकृतः प्रविष्टाः स्वाहा गतिनो इदं पौर्णमास्यै इदं न मम ॐ अग्नये स्वाहा